साक्षात् परब्रह्मा तस्मै श्री गुरुवे नमः आत्मन गुरुवे नमः परात्पर गुरुवे नमः परमेष्टि गुरु माता पिता गुरु चरण कमलेभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो एतत् कर्म प्रधान देवताभ्यो नमः पुण्यं पुण्याहं दीर्घमानस्थिति भवन्तो गुरुवर प्राप्त्यर्थे उद्भवं पुण्य फल प्राप्त्यर्थे मम पुत्राणां द्विजत्व प्राप्त्यर्थे उद्भवं पुण्य फल प्राप्त्यर्थे रणा देवतानां षोडशोपचार पूजन कृतेन उद्भवं पुण्यं तत्सश्री उद्भवं पुण्यान्ते षोडशोपचारोपचार पूजनं च महं करिष्ये देवताभ्यो नमः मिलित पंचामृतम् अर्पयितं मिलित पंचामृतान्ते सुमर्पयामि यथा गन्ध उद्वर्तन्ते ऋतां तव पदकमल मिश्राचार्य सवार पहले घोड़े रे कोण चढ़े मां अंबानो यशवार राते घोड़े रे रणे चढ़ा मां अंबानो सौवमणनो रे सुखलडुमा अधमणनी कूले रमजो जमजो रे गोरणियो तमे रमजो मां जमरात घोरय धात्री रे रातलणी मां मिश्राचार्य सवार बीजे घोड़े रे कोण चढ़े मां रांदलनो यशवार लीले घोड़े रे रणे चढ़ा रांदलनो यशवार रांदल मांगड़ी रे रणे चढ़ा षोडशजी शणगार सौवमणनो रे सुखलडो मां अधमणनी कूले रमजो जमजो रे गोरणियो तमे रमजो मां जमरात घोरय धारी रे रातलड़ी
મિશ્રાચાર્ય સવાર ત્રીજે ઘોડે રણે ચડામાં ઘોડિયારનો યસવાર ઘોડે ઘોડે રણે ચડામાં ઘોડિયારનો યસવાર ઘોડિયાર માવડી રણે ચડામાં સોળસજી શણગાર સવર્ણનો રે સુખલડુમાં અધમણની બોલે રમજો જમજો રે ગોરણીઓ તમે રમજો માં જમરાત ભોરય તારી રે રાતલડીમાં મિશ્રાચાર્ય સવાર ધર્મોટકા કર્મોટકા હિ પરમં મત યસ્ય પાશવેટસાનાસ્તે હાટકે ટકટકાયતે सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ओम नमः पार्वते पते हर हर महादेव हर આ